तापसासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृतिदेशशापशक्रं काक्षान्तिस्त्वदितरदेवतांशजानां शापेन प्रतितजरेत निर्जरेन्द्रे देवेष्वप्यसुरचितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्मात्यै स्तुतमहिमाचिरं ददानीं प्रादुष्यन् वरद पुरःपरेण धाम्ना हे देवादितिचकुलैर्विधाय सन्धिं पीयूषं परिमततेदि पर्यशाक्त्वं सन्दानं कृतवति दानवैसुरौघे मन्तानं नयति मदेन मन्दरात्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् गगेन्द्रे सत्यस्त्वं विनिहितवान् पयःपयोधौ आधाय द्रुतमत वासुकिं वरत्रां पादोदौ विनिहित सर्वबीजजाले प्रारब्धे मतनविदौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोत्सुरारिन् क्षुब्धाद्रौ शुभितदलोदरे तदानीं दुःखाब्धौ गुरुधरभारतो निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषीः प्राणैषी कमटतनुं कठोरपृष्ठां वज्रादिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोदे गुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाद मुन्निनेत उन्मग्ने जडिति तदादराधरेन्द्रे निर्मेतुर्दृढमिह सम्मदेन सर्वे आविश्य धृतयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्र न्यस्तैः स्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदात् उद्भ्रान्तानुनुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चितार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन् अमरगणान् न दैत्यसङ्गान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाळे तद्राब्धौ चिरमतितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।